श्रीमन्नारायणीयम् दशकम् 89। रमा जाने जाने यदिह तव भक्तेषु विभवो न सद्यः सम्पद्यस्तदिह मद कृत्वा दशमिनाम् प्रशान्तिम् कृत्वैव प्रदिशसि ततः काममखिलम् प्रशान्तेषु क्षिप्रम् न खलु भवदीये च्युतिकथा सद्यः प्रसादरुषितान् विधिशङ्करादीन् केचिद्विभो निजगुणानुगुणम् भजन्तः भ्रष्टा भवन्ति बत कष्टमदीर्घदृष्ट्या स्पष्टम् वृकासुर उदाहरणम् किलास्मिन् शकुनिजः स तु नारदमेकदा त्वरिततोषमपृच्छदधीश्वरम् स च दिदेश गिरीशमुपासितुम् न तु भवन्तमबन्धुमसाधुषु तपस्तप्त्वा घोरम् स खलु कुपितः सप्तमदिने शिरश्छित्त्वा सद्यः पुरहरमुपस्थाप्य पुरतः अतिक्षुद्रम् रौद्रम् शिरसि करदानेन निधनम् जगन्नाथाद्वव्रे भवति विमुखानाम् पशुभदीः मोक्तारम् बन्धमुक्तो हरिणपतिरिव प्रोद्रवत्सोऽथ रुद्रम् दैत्याभीत्यास्मदेवो दिशि दिशि वलते पृष्ठतो दत्तदृष्टिः तूष्णीके सर्वलोके तव पदमभिरोक्ष्यन्तमुद्वीक्ष्य शर्वम् दूरादेवाव्रतस्त्वम् पटुवटुवपुषा तस्थिषे दानवाय भद्रम् ते शाकुनेय भ्रमसि किमधुना त्वम् पिशाचस्य वाचा सन्देहश्चेन्मदुक्तौ तव किमुनकरोष्यङ्गुळीमङ्गमौळौ इत्थम् त्वद्वाक्यमूढः शिरसि कृतकरस्तोपतत् छिन्नपातम् भ्रंशो ह्येवम् परोपासितुरपि जगति शूलिनोऽपि त्वमेव भृगुम् किल सरस्वती निकटवासिनस्तापसाः त्रिमूर्तिषु समादिशन्नधिकसत्त्वताम् वेदितुम् अयम् पुनरनादरा दुदितरुद्धरोषे विधौ हरेऽपि च दिहिंसिषौ गिरिजयाधृते स्वामगात् सुप्तम् रमाङ्कभुविपङ्कजलोचनम् त्वाम् विप्रे विनिघ्नति पदेन मुदोत्थितस्त्वम् सर्वम् क्षमस्व मुनिवर्य भवेत् सदा मे त्वत्पादचिह्नमिह भूषणमित्यवादीः निश्चित्यते च सुदृढम् त्वयि बद्धभावाः सारस्वताम् मुनिवरादधिरे विमोक्षम् त्वामेवमच्युत पुनश्च्युतिदोषहीनम् सत्त्वोच्चयैकतनुमेव वयम् भजामः जगत्सृष्ट्याद्यौ त्वाम् निगमनिवहैर्वन्दिभिरिव स्तुतम् विष्णो सच्चित्परमरसनिद्वैतवपुषम् परात्मानम् भूमन् पशुपवनिता भाग्यनिवहम् परीतापश्रान्त्यै पवनपुरवासिन् परिभजे श्रीहरये नमः।